एकादशस्कन्धः अथ विंशोऽध्यायः। रागं सहना। उद्धव उवाच विधिश्च प्रतिषेधश्च निगमो हीश्वरस्य ते अवेक्षते रनिन्दाक्ष गुणं दोषं च कर्मणा प्रतिलोमानुलोमजम् द्रव्यदेशमयकालान् स्वर्गं नरकमेव च गुणदोषविदा दृष्टिम् अन्तरेण वचस्तव निःश्रेयसं कथं नृणाम् निषेधविधिलक्षणम् पितृदेव मनुष्याणां वेदश्चक्षुः तवेश्वर श्रेयस्त्वनुपलब्धेऽर्थे साध्य साधनयोरपि गुणदोषविदा दृष्टिः निगमाते न हि स्वतः निगमेनापवादश्च विदाया इति ह प्रमः। श्रीभगवानुवाच योगास्त्रयो मया प्रोक्ता ऋणां श्रेयो विदित्सया ज्ञानं कर्म च भक्तिश्च नोपायोऽन्योऽस्ति कुत्रचित् निर्विन्नानां ज्ञानयोगः यातिनामिह कर्मसु तेषु अनिर्विन्नचित्तानां कर्मयोगस्तु कामिनां यदृच्छया मत्कथादो जातशब्दस्तु यः पुमान् न निर्विन्नो नातिसक्तः भक्तियोगोऽस्य सिद्धिदः तावत् कर्माणि कुर्वीत न निर्विद्येत यावता मत्कथा श्रवणादौ वा श्रद्धा यावन्न जायते स्वधर्मस्थो यजन् यज्ञैः अनाशी काम उद्धव न याति स्वर्ग नरको यदि अन्यन्न समाचरेत् अस्मिन् लोके वर्तमानः स्वधर्मस्थो नघः शुचिः ज्ञानं विशुद्धमाप्नोति मद्भक्तिं वा यदृच्छया स्वर्गिनोऽपि एतमिच्छन्ति लोकं निरैनस्तदा साधकं ज्ञानभक्तिभ्याम् उभयं तदसाधकं न नरस्वर्गतिं काङ्क्षेत् नारकिं वा विचक्षणः न इमं लोकं च काङ्क्षेत् देहावेशात् प्रमाद्यते एतद्विद्वान् पुरा मृत्योः अभवाय घटेत सः अप्रमत्त इदं ज्ञात्वा मर्त्यम् अप्यर्थसिद्धिदम् छिद्यमानं यमैरेतैः कृतनीडं वनस्पतिं खगस्वकेतमुत्सृज्य क्षेमं याति ह्यलं पटः अहोरात्रैः छिद्यमानं बुद्ध्वायुः भयवे पतुः मुक्तसङ्गः परं बुद्ध्वा निरीह उपशाम्यति हृदेहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारं मयानुकूलेन नभस्पतेरितं पुमान् भवाब्धिं न तरेत् स आत्मः यदारम्भेषु निर्विन्नः विरक्तः संयतेन्द्रियः अभ्यासेन आत्मनो योगे धारयेत् अचलं मनः धार्यमानं मनो यर्हि भ्राम्यदाश्वनवस्थितम् अतन्द्रितोऽनुरोधेन मार्गेण आत्मवशं नयेत् मनोगतिं न विसृजेत् जितः प्राणो जितेन्द्रियः सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत् एष वै परमो योगो मनसः सङ्ग्रहः स्मृतः हृदयज्ञत्वं मन्विच्छन् दम्यसि एवार्वतो साङ्ख्येन सर्वभावानां प्रतिलोमानुलोमतः भवाप्ययावनुध्यायेत् मनो यावत् प्रसीदति निर्विन्नस्य विरक्तस्य पुरुषस्य उक्तवेदिनः
मनस्त्यजसि दौरात्म्यं चिन्तितस्यानुचिन्तया यमादिभिर्योगपतैः आन्वीक्षित्या च विद्यया ममार्च उपासना नान्ये योग्यं स्मरेन्मनः यदि कुर्यात् प्रमादेन योगी कर्म विगर्हितं योगेनैव ददेदम्भो नान्यत् तत्र कदाचन स्वे स्वेऽधिकारे यानिष्ठा सगुणः परिकीर्तितः कर्मणां जात्यशुद्धानाम् अनेन नियमकृतः गुणदोषविधानेन संगानां त्याजनिच्छया जातः श्रद्धो मत्कथासु निर्विण्णः सर्वकर्मसु वेद दुःखात्मकान् कामान् परित्यागेऽपि अनीश्वरः ततो भजेत मां प्रीतः श्रद्धालुः दृढनिश्चयः विषमानश्च तान् कामान् दुःखोदर्कांश्च गर्हयन् प्रोक्तेन भक्तियोगेन भजतो मास कृन्मुनेः कामा हृदया नश्यन्ति सर्वे मयि हृदि स्थिते विद्यते हृदय ग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि मयि दृष्टेऽखिलात्मनि तस्मात् मद्भक्तियुक्तस्य योगिनो वै मदात्मनः न ज्ञानं न च वैराग्यं प्रायः श्रेयो भवेदिह यत्कर्मभिर्यत्तपसा ज्ञानवैराग्यतश्च यत् योगेन दानधर्मेण श्रेयोभिरितरैरपि सर्वं मद्भक्तियोगेन मद्भक्तो लभते जसा स्वर्गापवर्गं मद्धाम कथञ्चित् यदि वाञ्छति न किञ्चित् साधवो धीरा भक्ता हि एकान्तिनो मम वाञ्छन्त्यपि मया दत्तम् कैवल्यम् अपुनर्भवम् नैरपेक्ष्यं परं प्राहुः निःश्रेयसमनल्पकम् तस्मान्निराशिषो भक्तिः निरपेक्षस्य मे भवेत् न मय्येकान्तभक्तानां गुणदोषोद्भवा गुणाः साधूनां समचित्तानां बुद्धेः परमुपेयुषाम् एवमेतान् मयादिष्टान् अनुतिष्ठन्ति मे पथः क्षेमं विन्दन्ति मत्स्थानम् यद्ब्रह्मवरमं विदुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे विंशोऽध्यायः। श्री अरगे नमः, श्री अरगे नमः, श्री अरगे नमः। गोपिका जीवनस्मरणं गोविंद गोविंद। प्रेमिकेन्द्र गुरुनाथ महाराज की जय।